देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरुचरणारविन्दाभ्यां ध्यायामि आवाहयामि अक्षरान् समर्पयामि दिव्यचन्दनम्। ॐ श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठं चन्दनं प्रतिगृह्यतां। चन्दनं समर्पयामि। चन्दनोस्य परि अलङ्करणार्थे अक्षरान् समर्पयामि। नाना परिमल सकल सौभाग्य मंगल द्रव्याणि अर्पयामि। ऋतुकालोद्भवपुष्पाणि समर्पयामि। माल्यादीनि सुगन्धेनि मालत्यादिमय प्रभुव मया तानि पूजार्थं पुष्पाणि प्रतिगृह्यतां। सद्गुरु साईनाथाय नमः। गन्धाक्षपुष्पाणि समर्पयामि। स्थापितधूपमाघ्रापयामि। दीपं दर्शयामि। धूपदीपान्तरेण आसावाहित नैवेद्यं चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय दृष्टिदोषपरिहारार्थं तुलसीदलपत्रेण पुष्पेण आच्छाद्य ॐ श्री साईनाथाय नमः इति मूलमन्त्रेण सम्प्रोक्ष्य ग्रासमुद्रां परादर्श नाभ्या आसीदन्तर्शकोशीर्षोद्यौः सममृतः पद्भ्यां भूमिदिशः स्तोत्रातालुकां कल्पयन्। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। पूर्णब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तं प्रक्षालं वीडाकुजिभृताम्बुल व्यापारिकद्रव्यलक्षणां समर्पयामि। प्रत्यक्ष धूपदीप नैवेद्यः। ॐ।